नमस्ते गुरु, गुरु विष्णु गुरु देवो महेश्वरः परं ब्रह्मा तस्मै गुरवे नमः विश्वं तर्पणा दृश्यमान नगरी कुरुते प्रबोध समये स्वात्मानमेवद्वयं श्रीदक्षिणातये नमः नमस्कारं समर्पयामि श्रीदक्षि जगदिदम् प्राज्ञा निर्विकल्पं पुनर्ज्ञाय कल्पितदेशकालकलना वैचित्र्य चित्रीकृतं मायवीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया श्रीदक्षिण यो श्रितान्यचरणाद्भविन्ना पुनरावृत्तिभवाम्बो निधौ श्रीदक्षिणामूर्तये नमः नमस्कारं समर्पयामि मर्पयामि शुरादिकरणद्वार बहिः स्पन्दते जाननीति तमे बान्तामनुपातेतत्समस्तं जगत् श्रीदक्षिणा दक्षिणामूर्तये नमः नमस्कारं समर्पयामि नमः नमस्कारं समर्पयामि रघुग्रस्तदिवाकरेन्दुसदृशो माया सन्मात्रः यो बु सुषुत्पुतः पुमान् प्राक् स्वप्तमिति प्रबोदसमये प्रत्यभिज्ञायते श्रीदक्षिणामूर्तये नमः नमस्कारं समर्पयामि बाल्यादिष्टपि जग्रदादिषु तथा स स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रय श्रीदक्षिणामूर्तये नमः नमस्कारं समर्पयामि विश्वं पश्यति कार्यकारणतया स्वस्वामि सम् चार्यतय तथैव पितृपुत्राध्यात्मना वेदतः स्वप्ने जागृतिपाय एष पुरुषो माय परिभ्रामितः श्रीदक्षिणामूर्तये नमः नमस्कार

सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमस्मिंस्तवेदेनस्य श्रवणार्थदर्त मननाद्य नाथ सङ्कीर्तनात् सर्वात्मत्वमहाविभुधि सहितं च्यातीश्वरत्वं स्वतः श्रीदक्षिणामूर्तये नमस्कारं समर्पयामि इति श्रीशङ्कराचार्यविरचितदक्षिणामूर्तिस्तोत्रपूर्वकप्रदक्षिण नमस्कारं समर्पयामि ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವೀಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು